इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना आधुनिकीकरणम् आत्मनिर्भरतां चालक्ष्य ध्यानं केन्द्रितम्। सहैव विगतेष्वेकादश वर्षेषु भारतस्य रक्षाक्षेत्रे उल्लेखनीय परिवर्तनं प्रशंसितम्। विदेशमन्त्रिणा डॉक्टर जयशंकरेण प्रतिपादितं यत् भारतदेशोपरि आतंकिनाम् आक्रमणं न कदापि सहिष्यते। उत्तरपश्चिमभारते भीषणतापतरङ्गस्य प्रकोपः समारब्धः। ऋतुविज्ञानविभागेन ऑरेंज अलर्ट इति सञ्चेतना प्रसारिता। ऑस्ट्रियायाम् अद्य एकस्मिन् वरिष्ठविद्यालये सञ्जाते गोलिकाप्रहारे न्यूनातिन्यूनं 10 जनाः मृताः। अपि च ऑस्ट्रियन रेस वॉकिंग चैम्पियनशिप क्रीडायां महिलासु प्रथमं स्थानं प्रियंका गोस्वामिना प्राप्तम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना विगतेष्वेकादश वर्षेषु भारतस्य रक्षाक्षेत्रे उल्लेखनीय परिवर्तनं प्रकाशितम्। सोशल मीडिया सन्देशे प्रधानमन्त्रिणा कथितं यत् केन्द्रेण रक्षोत्पादने आधुनिकीकरणम् आत्मनिर्भरतां चालक्ष्य ध्यानं केन्द्रितमस्ति। तेन कथितं यत् एतत् उत्साहजनकं दृश्यं भविष्यति यत् कथं भारतीयजनाः राष्ट्रस्य सुदृढीकरणाय एकत्रिताः भवन्ति। रक्षामन्त्रिणा राजनाथसिंहेन प्रोक्तं यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे विगतेष्वेकादश वर्षेषु भारतस्य रक्षाक्षेत्रे ऐतिहासिकं परिवर्तनम् अभवत्। सोशल मीडिया सन्देशे श्रीसिंहेन प्रकाशितं यत् प्रधानमन्त्रिणः नेतृत्वे क्षेत्रमिदं वैश्विकविश्वासस्य परिणामस्वरूपम् आत्मनिर्भरता दिशि उत्तरोत्तरं समेधते। विदेशमन्त्रिणा डॉक्टर जयशंकरेण प्रतिपादितं यत् यदि भारतदेशे आतंकिनाम् आक्रमणं भवति तर्हि आक्रमणकारिणः नैव विमोचयिष्यन्ते। विदेशमन्त्रिणा स्वीय फ्रांस यात्रावधौ वक्तव्यमिदं प्रदत्तम्। तेन इदं सबलं प्रतिपादितं यत् पाकिस्तानेन सार्धं स्वीय दृढसम्बन्धसन्दर्भे चीनदेशः आतंकवादम् उत्पाटयितुं स्वीय अस्पष्टतायाः मापदण्डं नैव सहिष्यते। तेन इदमपि भणितं यत् कोविड महामार्याः अनन्तरं निलम्बितवैमानिकसेवाः पुनः प्रारब्धुं चर्चा सञ्जाता। तत्र जयशंकरेण लक्ज़मबर्ग देशे भारतीय समुदायीय प्रतिनिधिभिः साकं सम्भाषणं विहितम्। केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः प्रोक्तवान् यत् वैज्ञानिकेभ्यः नवोन्मेषकेभ्यः नीतिनिर्मातृभ्यः अयम् उपयुक्तसमयः वर्तते। समेऽपि एकीभूय समावेशी पारिस्थितिकी तन्त्रस्य सुदृढीकरणं कर्तुमर्हन्ति, येन अशक्तजनानां सशक्तीकरणं भविष्यति। हैदराबादे युववैज्ञानिकानाम् अन्ताराष्ट्रिय सम्मेलनस्य ग्लोबल यंग अकादम्याः वार्षिकोपवेशनं सम्बोधयता श्रीप्रधानेन वैज्ञानिकानां विकसित भारतस्य मानवकेन्द्रितविकासस्य च दृष्ट्या सहकार्यं कर्तुम् आह्वानं कृतम्। We are working with what? Under International Solar Alliance, 110 countries collaborated with clean energy. Coalition of Disaster Resilience Infrastructure, CDRI, builds climate-safe roads, buildings and systems. Mission Life, a global lifestyle movement for environment, inspiring over 100 million people. India Science and Research Fellowship brings scholars from 45 plus countries for joint research. This is Vishwa Bandhutva, global friendship through science. संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज़ ऑन एआईआर मोबाइल ऐप इत्यत्रापि समुपलब्धो भविष्यति। भारत ऋतुविभागेन अद्य दिल्ली, हरियाणा, चंडीगढ़, जम्मूकश्मीर, लद्दाख, मध्यप्रदेश, पंजाब, राजस्थान, उत्तरप्रदेशेषु तापतरङ्गस्य पूर्वानुमानं प्रकटीकृतम्। विभागेन आगामिदिनद्वयोः कृते ऑरेंज अलर्ट सञ्चेतनापि प्रसारिता। विभागेन तापतरङ्गैः स्वस्य रक्षणार्थं जनाः सञ्चेतिताः। राजस्थाने अनेकेषु मण्डलेषु अधिकतमं तापमानं 45 डिग्री सेल्सियस् मितात् अधिकं तापमानं भविष्यति, येन सामान्य जीवनं
प्रभावितं भवितुमर्हति। जम्मूप्रदेशे तापतरङ्गस्य परिस्थितयः अद्यापि व्याप्ताः सन्ति। साम्बामण्डले सर्वाधिकतापमानं प्रायः 46 डिग्री सेल्सियस् मितम् अभवत्। श्रीनगरे 33 डिग्री सेल्सियस् उच्चतमतापमानं समङ्कितम्। ऑस्ट्रियायाम् अद्य एकस्मिन् वरिष्ठविद्यालये सञ्जाते गोलिकाप्रहारे न्यूनातिन्यूनं 10 जनाः मृताः। स्थानीयवार्ताहरविवरणानुसारेण अस्यां घटनायां विद्यार्थिनः अध्यापकाः च समाविष्टाः आसन्। आरक्षिदलेन तत्र सफलतया परीक्षणमपि कृतम्। गोयल स्विट्जरलैंड केन्द्रीय वाणिज्य उद्योगमन्त्री पीयूष गोयलः स्विट्जरलैंड देशस्य यात्रावधौ भारत EFTA व्यापारार्थिक सहभागिता संधि विषये विचारं कृतवान्। सोशल मीडिया सन्देशे श्रीगोयलः उक्तवान् यत् सः सहभागितया उत्पन्नानां भारत स्विट्जरलैंड देशयोः मध्ये व्यापारस्य निवेशस्य च अवसरेषु सहभागितासु उदीयमानमार्गेषु च चर्चां कृतवान्। वार्ताहरैः सह वार्तालापं कुर्वन् मन्त्री अवदत् यत् अद्यत्वे विश्वं भारतं न केवलं विश्वस्य द्रुततरं वर्धमानं बृहत् अर्थव्यवस्थाम् अपितु व्यापारं कर्तुं सर्वोत्तमस्थानमपि स्वीकरोति। सः अवदत् यत् भारतमधुना सर्वाधिकं प्राधान्यं निवेशस्य गन्तव्यं वर्तते। Prime Minister Narendra Modi in the last 11 years has taken the country from a fragile 5 economy to a top 5 country. While you are all aware of all the macroeconomic parameters that have been strengthened in the last 11 years, while you are all aware of the outstanding progress India has made, the Indian economy has made, the work that's happened to reduce extreme poverty. You saw the last numbers come out 2 days back. Poverty has come down to a single digit, barely 5% under Prime Minister Narendra Modi's leadership in the last 11 years. जम्मूकश्मीरे राजौरी जनपदे सुरक्षाबलैः आतङ्किनां निगडनक्षेत्रं ध्वस्तीकृतम्। इदम् आतङ्किनां सुरक्षाभटानां मध्ये संयुक्त अन्वीक्षकाभियानं वर्तते। सम्बद्धजनाः साम्प्रतं यावत् नैव निगृहीताः। इंटरनेशनल स्पेस स्टेशन इत्यस्य कृते एक्सियोम चतुर्मिशनस्य प्रक्षेपणं ऋतोः दुष्प्रभावेण एकदिनस्य कृते स्थगनं कृतम्। भारतीय अंतरिक्ष अनुसंधान संगठनेन एषा सूचना सोशल मीडियातः प्रदत्ता। इसरो इत्यस्य प्रमुखस्य डॉक्टर वी नारायणन् इत्यनेन लिखितं यत् ऋतुस्थितिकारणात् भारतीय अन्ताराष्ट्रिय अंतरिक्षस्थानकं प्रति प्रेषयितुम् एक्सियोम चतुर्मिशनस्य प्रक्षेपणं जून मासस्य 10 दिनाङ्कस्य स्थाने 11 जून दिनाङ्कं यावत् स्थगितम्। अग्रिमः प्रक्षेपणसमयः जून मासस्य 11 दिनाङ्के सायं 5:30 भविष्यति। अद्य दिल्ल्याः द्वारका सेक्टर 13 साबाद अपार्टमेंट इत्यस्य 7मे तले एकस्याम् अग्निदुर्घटनायां बालकद्वयं समेत्य एकः जनः मृत्युमुपगतः। दिल्ली अग्निसेवा प्रभागेन घटनासन्दर्भेऽस्मिन् प्रतिपादितं यत् 7 जनाः 7मतलात् अधः निपतिताः, चिकित्सालये च मृताः इति सूचिताः। ऑस्ट्रियन रेस वॉकिंग चैंपियनशिप क्रीडायां महिलासु प्रथमं स्थानं प्रियंका गोस्वामिना सम्प्राप्तम्। गोस्वामी 10 किलोमीटर मितस्य धावनं मिनिट् 54 क्षणोत्तर 47 निमेषेषु कृतवती। एकवारं पुनः मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना आधुनिकीकरणम् आत्मनिर्भरतां चालक्ष्य ध्यानं केन्द्रितं। सहैव विगतेषु 11 वर्षेषु भारतस्य रक्षाक्षेत्रे उल्लेखनीय परिवर्तनं प्रशंसितम्। विदेशमन्त्रिणा डॉक्टर जयशंकरेण प्रतिपादितं यत् भारतदेशोपरि आतङ्किनाम् आक्रमणं न कदापि सहिष्यते। उत्तरपश्चिम भारते भीषणतापतरङ्गस्य प्रकोपः समारब्धः। ऋतुविज्ञानविभागेन ऑरेंज अलर्ट इति सञ्चेतना प्रसारिता। ऑस्ट्रियायाम् अद्य एकस्मिन् वरिष्ठविद्यालये सञ्जाते गोलिकाप्रहारे न्यूनातिन्यूनं 10 जनाः मृताः। अपि च ऑस्ट्रियन रेस वॉकिंग चैंपियनशिप क्रीडायां महिलासु प्रथमं स्थानं प्रियंका गोस्वामिना इत्यनया सम्प्राप्तम् इति वार्ताः।